आम् विकल्पेन करोति शकारस्य स्थाने छकारादेशं करोति पुनः झयः परस्य शस्य स्थाने छकारादेशः अनेन क्रियते। तर्हि अस्य उदाहरणं यच्छन्ति तद् शिवः इति। तद् अस्ति पुनः शिवः अस्ति। शिवः अस्तु तद् शिवः अस्ति। अत्र झय प्रत्याहारस्थः कः अस्ति? दकारः झय प्रत्याहारे आगच्छति। ततः परं शकारः अस्ति। अस्ति खलु? द्वारं पितदन्ति चेत् ततः परं शकारः अस्ति। पुनः इकारः वर्तते। इकारः अट् प्रत्याहारे आगच्छति खलु? अतः अत्रापि षष्ठ्योटि इत्यनेन शकारस्य स्थाने छकारादेशः प्राप्तः। सम्यक् खलु? किन्तु अत्र पश्यन्तु एतत् झल् तु अस्ति एव। एतत् निश्चितं झल् अस्ति। अस्तु पुनश्च अत्र पश्यन्तु एकं झल् नहीं झय अस्ति खलु? झय प्रत्याहारः अपेक्षितः खलु? झल् न अपेक्षितः, झय अपेक्षितः। अस्तु झय अस्ति। तर्हि खरिच इति सूत्रम् अस्माभिः पठितं खलु? अनेन किं क्रियते वदन्तु एकवारं। खरि परे झलां चर्तुं विधीयते खलु? अस्तु तर्हि अयं झय अपि अस्ति, झल् अपि अस्ति। झल् प्रत्याहारे अपि आगच्छति खलु दकारः। अतः पुनः खर् प्रत्याहारस्थवर्णः शकारः अस्ति। अस्ति खलु? तर्हि खरि च इति सूत्रं षष्ठ्योटि इति सूत्रं बाधयिष्यति। कुतः इति चेत् षष्ठ्योटि इत्यस्याः संख्या अस्ति अष्टमाध्यायस्य चतुर्थपादस्य त्रिषष्टितमं सूत्रमिदं। पुनः खरिच इत्यस्य संख्यां पश्यामः चेत् पञ्चपञ्चाशत्तमं सूत्रमस्ति। अस्तु अत्र पश्यन्तु षष्ठ्योटि इत्यस्यापि प्राप्तिः अस्ति, खरिच इत्यस्यापि प्राप्तिः अस्ति। अतः खरिच इति सूत्रं पूर्वत्रिपादिशास्त्रम् अस्ति खलु? अस्ति। अतः पूर्वत्रिपादिशास्त्रं परत्रिपादिशास्त्रं बाधयिष्यति। सम्यक् खलु? तर्हि खरिच इति यदा अत्र प्रवृत्तुम् आगच्छति, यदा कार्यं कर्तुम् अत्र आगच्छति, पुनः एकम् इतोपि सूत्रं स्तोश्चुनाश्चु इति सूत्रम् अस्माभिः पठितम्। अस्तु यदा खरिच इति सूत्रम् अत्र वदति यत् मम विषयः अस्ति अयं षष्ठ्योटि इत्यस्य प्रवृत्तिः न भविष्यति, तदानीं स्तोश्चुनाश्चु इति सूत्रं ततः परमपि आगच्छति। वदति भवतः अपि प्रवृत्तिः न शक्यते यतोहि भवतः पूर्वं मम विषयः अयम्। अस्तु अतः अस्य संख्या का इति स्तोश्चुनाश्चु इत्यस्य संख्यां पश्यामश्चेत् अत्र पश्यन्तु सर्वप्रथमं षष्ठ्योटि इत्यस्य विषयः तु आसीत्, किन्तु खरिच इत्यस्यापि विषयः अस्ति इति कृत्वा खरिच इत्यनेन षष्ठ्योटि इत्यस्य बाधः जातः। ततः परम् अत्र स्तोश्चुनाश्चु इत्यस्यापि विषयः अस्ति खलु? अत्र तवर्गः अस्ति दकारः। दकारः झय अपि अस्ति, झल् अपि अस्ति, तवर्गेषु अपि आगच्छति खलु? आगच्छति। अतः तवर्गानन्तरम् अत्र शकारः अस्ति। अस्ति खलु? अतः स्तोश्चुनाश्चु इत्यस्य विषयः भवति खलु? स्तोश्चुनाश्चु इत्यस्य विषयः भवति। स्तोश्चुनाश्चु च पुनः इत्युक्ते पूर्वत्रिपादी अस्ति, खरिच इत्यपेक्षया अपि पुनः षष्ठ्योटि इत्यपेक्षया अपि। अतः अत्र सर्वप्रथमं स्तोश्चुनाश्चु इत्यस्य प्रवृत्तिः भविष्यति। स्तोश्चुनाश्चु प्रवृत्तिः अत्र भविष्यति वा? स्तोश्चुनाश्चु इत्यस्य प्रवृत्तिः वदन्तु।
अस्ति शिवः। शात् इत्यपि अस्ति। शात् इति सूत्रं यद् अस्ति पश्यन्तु, अत्र एकः संशयः जातः। शात् इति अस्ति किन्तु तत्र शकारात् परे तवर्गः यदा भवति तदा निषेधः क्रियते, किन्तु अत्र शकारात् परे तवर्गः नास्ति, अपि तु तवर्गात् परे शकारः अस्ति। सम्यक् खलु? अतः अत्र स्तोश्चुनाश्चु इत्यस्य विषयः भवति। पूर्वं षष्ठोटि इति सूत्रम् अस्ति, तत् सूत्रं प्रबाद्य खरिच इत्यस्य विषयः भवति। पुनः तदपि बाधयित्वा स्तोश्चुनाश्चु इति सूत्रम् अत्र प्रवर्तते, यतोहि एतद् द्वयापेक्षया अपि पूर्वत्रिपादिशास्त्रम् अस्ति स्तोश्चुनाश्चु इति शास्त्रम्। अस्तु, तर्हि तद् शिवः इत्यत्र कः आदेशः भविष्यति? स्तोश्चुनाश्चु इत्यनेन दकारस्य स्थाने कः आदेशः भविष्यति? जकारः भविष्यति खलु, चवर्गस्य तृतीयाक्षरम्। अतः तज पुनः शिवः। अस्तु, सर्वप्रथमं स्तोश्चुनाश्चु इत्यस्य प्रवृत्तिः। इतः परं पश्यन्तु, इदानीमपि खरिच इत्यस्य विषयः अस्ति खलु। अतः पूर्वं यद्यपि बाधितं, किन्तु एतत् शास्त्रप्रवृत्त्यनन्तरं यदि तस्य विषयः अस्ति चेत् प्रवर्तते इति अस्माभिः दृष्टमस्ति पूर्वम्। अतः इदानीं खरिच इति प्रवर्तते। खरिच इत्यनेन किं क्रियते? एतत् झलप्रत्याहारस्थः अस्ति, पुनः अत्र इत्युक्ते झलां चर्तुं विधीयते खलु, अतः अस्य चर्तुं करिष्यते। तेन जकारस्य स्थाने कः आदेशः? चर इति प्रथमाक्षरं भवति खलु, अतः चकारः। तच् शिवः। एतत् केन सूत्रेण जातम्? खरिच इति सूत्रेण। तच् पुनः शिवः। अस्तु, इदानीम् अत्र पश्यन्तु, अत्रापि तच् शिवः इत्यवस्थायाम् अपि षष्ठोटि इत्यस्य विषयः भवति। यतोहि झयः परस्य इत्युक्ते झयः परस्य शस्य छत्वं विधीयते अटिपरे, तर्हि झय प्रत्याहारे चकारोऽपि आगच्छति खलु, अतः अयं झय अस्ति इदानीं। पुनः अत्र शकारः अस्त्येव, पुनः अट् प्रत्याहारस्थ इकारः अपि अस्ति, अतः षष्ठोटि इत्यस्य विषयः अस्ति अत्र, अस्ति खलु। अतः इदानीं शकारस्य स्थाने छकारः भविष्यति, किन्तु षष्ठोटि इति विधिः नित्यं वैकल्पिकं वा? वैकल्पिकम् अस्ति। अतः एकस्मिन् पक्षे छकारादेशः, एकस्मिन् पक्षे छकारादेशः न। सम्यक् खलु? तर्हि यस्मिन् पक्षे छकारादेशः भवति शकारस्य स्थाने, तदानीं तच् पुनः तच्छिवः एवं लिखामः, तच्छिवः इति रूपं निष्पद्यते। अस्तु, पुनः यदा शकारस्य स्थाने शकारादेशः न भवति तदानीं तच् शिवः एवं रूपं निष्पद्यते। एतत् स्पष्टं खलु? स्पष्टमस्ति? अत्र बाध्यबाधकभावः केन सूत्रेण जातः? पश्यन्तु, एतत् पूर्वत्रिपादिशास्त्रं, तदपेक्षया एतत् परं, तदपेक्षया एतत् परम्। अतः स्तोश्चुनाश्चु इति खरिच षष्ठोटि इति सूत्रद्वयं प्रबाधयिष्यति इति केन उच्यते? केन सूत्रेण उच्यते? आम्, पूर्वत्र सिद्धं। पूर्वत्रिपाद्यपेक्षया परत्रिपादिशास्त्रम् असिद्धं भवति इत्यपि तस्य एकः अंशः भवति अर्थस्य। पुनः अत्रापि खरिच षष्ठोटि इत्यनयोः बाध्यबाधकभावः तेनैव निश्चीयते, इत्युक्ते खरिच इति षष्ठोटि इति सूत्रं बाधयिष्यति। किन्तु स्तोश्चुनाश्चु इत्यस्य प्रवृत्त्यनन्तरं यदि खरिच इत्यस्य विषयः अस्ति चेत् तत् प्रवर्तते। पुनः अस्य प्रवृत्त्यनन्तरं यदि षष्ठोटि इत्यस्य विषयः अस्ति चेत् अयमपि प्रवर्तते। अस्तु, सम्यक् खलु? एतदेव इदानीं वयं ग्रन्थं पश्यामः चेत् अवगमः भविष्यति। पश्यन्तु, अत्र लिखितं षष्ठोटि इत्यस्य अर्थः अस्माभिः दृष्टः आसीत् यः। उदाहरणम् अत्र लिखन्ति, तद् शिव। तद् शिव इत्यत्र दस्य श्रुत्वेन
दस्य श्चुत्वेन इत्युक्ते दकारः अस्ति, दकारस्य अत्र श्चुत्वं कृतं खलु जकारादेशः। केन सूत्रेण? स्तोश्चुनाश्चु। तदेव अत्र लिखन्ति दस्य श्चुत्वेन जकारे, श्चुत्वेन जकारः कृतः अत्र खलु, अतः श्चुत्वेन जकारे कृते पुनः खरिच, खरिच इति जकारस्य चकारः, खरिच इति शास्त्रेण जकारस्य चकारादेशः कृतः खलु, तदेव अत्र लिखितं चकारः। पुनः लिखन्ति एतदर्थम् अत्र सूत्रोल्लेखः न कृतः, यतोहि प्रकृतसूत्रस्यैव उदाहरणमिदं भवति। षष्ठ्योटि इत्यस्यैव भवति खलु, अत्र इदानीं षष्ठ्योटि इत्यस्य प्रवृत्तिः न लिखितं, किन्तु अत्र अस्माभिः अवगन्तव्यं तच्च शिवः इत्यवस्थायां षष्ठ्योटि इति सूत्रस्य प्रवृत्त्या रूपद्वयं भवति। तच्च शिवः, तच्च शिवः, तच्च शिवः, तच्च शिवः, एतद् रूपद्वयं भवति। कुतः इति चेत् षष्ठ्योटि इति शास्त्रं विकल्पेन कार्यं करोति। अत्र अन्यतरस्याम् इति पदं कुतः आगच्छति, एकवारं वदन्ति वा? षष्ठ्योटि इत्यत्र अन्यतरस्याम् इति लाभः कुतः भवति? झया इति अन्यतरस्याम् इत्यतः सत्यं, झयः पदमपि तथा एव आगच्छति, पुनः अन्यतरस्यां पदमपि तथैव आगच्छति। तथैव एतत् स्पष्टं खलु इदानीं? स्पष्टमस्ति? तर्हि एतस्य अन्यमपि उदाहरणं पश्यामः, पुनः अग्रे चलिष्यामः। यावत् अस्ति पुनः शक्यम् अस्ति, पुनः शक्यम्, पुनः शक्यम् अस्ति। अत्र पूर्वम् अत्र सर्वप्रथमं कस्य विषयः अस्ति? षष्ठ्योटि इत्यस्य अस्ति खलु, षष्ठ्योटि इत्यस्य अस्ति। अत्र सर्वत्र प्रायः सर्वत्र न वक्तुं शक्यते, किन्तु अस्मिन् उदाहरणे अपि सूत्रद्वयं प्रवर्तते। षष्ठ्योटि अस्यापि विषयः अस्ति, किन्तु अत्र शकारः अस्ति, तवर्गः अस्ति चेत् कस्य विषयः अस्ति? स्तोश्चुनाश्चु इत्यस्यापि विषयः अस्ति। अतः पूर्वं स्तोश्चुनाश्चु इत्यस्य प्रवृत्तिः भविष्यति खलु, यतोहि षष्ठ्योटि इति परत्रिपादिशास्त्रम्। अतः तकारस्य चकारादेशः केन सूत्रेण? आम्, यावच् पुनः शक्यम्। इदानीं पुनः षष्ठ्योटि इत्यस्य विषयः भवति, अतः शकारस्य स्थाने इदानीं कः आदेशः भविष्यति? पश्यन्तु, अत्र यद्यपि ककारः दृश्यते शकारानन्तरं, किन्तु अत्र शकारः अस्ति, पुनः अकारः अस्ति। अयम् अकारः अट् प्रत्याहारे आगच्छति खलु, अतः अत्र शकारस्य स्थाने छकारादेशः विकल्पेन भविष्यति। एकस्मिन् पक्षे भवति, एकस्मिन् पक्षे न भवति। तर्हि यस्मिन् पक्षे भविष्यति तर्हि यावत् शक्यम् अस्माभिः प्रयुज्यते खलु, बहुधा उपयुज्यते अयं शब्दः, यावत् शक्यं। सम्यक् खलु? पुनः यावत् शक्यम् इत्यपि भवति। अत्र यावत् शक्यम्, अत्र छकारादेशः केन सूत्रेण जातम्? षष्ठ्योटि इति सूत्रेण। एवम् अन्यान्यपि उदाहरणानि अस्माभिः द्रष्टव्यानि, यद्यपि अत्र एकमेव उदाहरणं दत्तमस्ति। अस्तु, पुनः अस्मिन् सूत्रे एकं वार्तिकं दत्तमस्ति। वार्तिककारेण उच्यते छत्वम् अमीति वाच्यम्, छत्वम् अमीति वाच्यम् इति उक्तमस्ति वार्तिककारेण। छत्वम् अमीति वाच्यम्, अस्य कः अर्थः इति पश्यामः। छत्वम् अमीति वाच्यम्,
अतिरिक्तं वचनं कृतमस्ति अत्र। छत्वं, छत्वम् इत्युक्ते छत्वं तु छकारादेशः। छत्वं कस्य उक्तमस्ति सूत्रे? शकारस्य उक्तमस्ति, अतः शकारस्य छत्वं, शकारस्य श इत्यस्य छत्वम्, एवम् अवगच्छन्तु। शकारस्य छत्वं वाच्यम्, एतदुक्तं, शकारस्य छत्वं वाच्यं, किन्तु कदा? अमि इति, अमि परे। इत्युक्ते तत्र किम् उक्तमस्ति? षष्ठो अटि, तत्र अटि उक्तं खलु सूत्रे। एते वदन्ति छत्वम् अमि इति वाच्यम्। अमि, अमि परे अपि शकारस्य छत्वं वाच्यम्। इत्युक्ते अमि इत्युक्ते अम प्रत्याहारे परे। अट् प्रत्याहारे कुतः आरभ्य कुत्र पर्यन्तं वर्णाः आगच्छन्ति? आम्, तर्हि अट् प्रत्याहारे हयवरट् इति सूत्रस्य टकारपर्यन्तम् अत्र प्रत्याहारः गृह्यते, किन्तु अम् प्रत्याहारं स्वीकुर्मः चेत् आम्, यमगणनं पर्यन्तं स्वीकरिष्यते। तर्हि यमगणन एतद् अपि भवति अट् अतिरिक्तं चेत् शकारस्य स्थाने छकारः वक्तव्यः। इत्युक्ते अम् प्रत्याहारस्थः अपि वर्णः अस्ति चेदपि शकारस्य स्थाने छकारः वक्तव्यः इत्येव वार्तिककारस्य आशयः अस्ति। छत्वम् अमि इति वाच्यम्। इति इत्युक्ते यः अर्थः भवता पूर्वम् उक्तं तत् अमि परे अपि तस्य छत्वं भवति इति वक्तव्यम्। भवता पूर्वम् उक्तं सस्य छः भवति झयः परस्य, इत्युक्ते इति इत्यनेन पश्यन्तु, इदानीं झयः परस्य शस्य छत्वं विधीयते खलु, अस्य छत्वं विकल्पेन विधीयते, अतः अयं सर्वोऽपि अर्थः स्वीकरिष्यते। इति पदेन छत्वम् अमि इति वाच्यम् इत्यनेन अत्र इति पदं यद् दत्तं तेन सम्पूर्णोऽपि अर्थः यः पूर्वं उक्तं यत् पूर्वं सिचुएशन् यद् दत्तम् अस्माकं कृते, या परिस्थितिः दत्ता, यस्यां परिस्थितौ शकारस्य छकारादेशस्य विधानं कृतं, तेषां सर्वेषामपि अत्र ग्रहणं भविष्यति। अतः झयः परस्य सस्य छत्वं वाच्यं, कदा? अमि अपि वाच्यम्, अमि परे वाच्यम्, अम् परे, अम् प्रत्याहारे परे, केवलम् अट् परे न। इत्युक्ते यम न इत्यपि भवति चेत् अडतिरिक्तं तदानीम् अपि शकारस्य स्थाने छकारादेशः। पुनः अस्य उदाहरणं यच्छन्ति, अस्य उदाहरणम् अस्ति तत् श्लोकेन। तद् अस्ति, पुनः श्लोकेन अस्ति। तद् अस्ति, तद् इति सर्वनामपदमस्ति खलु, श्लोकेन तद् इति सर्वनामशब्दः अस्ति, पुनः श्लोकेन इति पदमस्ति। अत्र पश्यन्तु, आं वदन्तु। फलकं कस्मैश्चित् दृश्यते? अस्तु, तर्हि नेट्वर्क् समस्या स्यात्। अत्र पश्यन्तु, अत्र दकारः अस्ति, झय अस्ति, सम्यक् खलु? पुनः अत्र शकारः अस्ति खलु? पुनः शकारानन्तरम् इदानीम् अत्र कः वर्णः? वदन्तु। लकारः अस्ति। यतोहि इदानीम् अत्र लकारः पुनः ओकारः एवं कृत्वा वर्णाः सन्ति। अस्तु, अतः शकारानन्तरम् अत्र लकारः अस्ति। तर्हि अत्रापि पश्यन्तु, अत्रापि पूर्वं स्तोश्चुनाश्चु इत्यस्य विषयः आगच्छति। पूर्वं झयः परस्य शकारः अस्ति, पुनः लकारः अस्ति। षष्ठ्युति इति सूत्ररीत्या विचारयामश्चेत् अत्र शकारस्य स्थाने छकारादेशः न प्राप्तः खलु, यतोहि अयं लकारः अट् अस्ति वा? नास्ति खलु, तर्हि अयम् अट् नास्ति, अतः षष्ठ्युति इत्यस्य अत्र प्राप्तिः नास्ति। पुनः कस्य सूत्रस्य प्राप्तिः अस्ति इति पश्यामश्चेत् अत्र तवर्गः अस्ति, पुनः शकारः अस्ति।
किं सूत्रं प्रभुतिष्ठति वदन्तु? स्तोश्चुनाश्चु इति। अतः अत्र दकारस्य स्थाने श्चुत्वं विधास्यते। तर्हि कः आदेशः? कः आदेशः भविष्यति? जकारादेशः। तज् पुनः श्लोकेन इति इदानीं द्रक्ष्यामः। तज् इति आदेशं कुर्मः। स्तोश्चुनाश्चु इति सूत्रेण अत्रापि तज् इति आदेशः जातः। पुनश्च अत्र पश्यन्तु, अत्र जकारः अस्ति, पुनः शकारः अस्ति। शकारः खट् प्रत्याहारे अस्ति खलु? शकारः खट् प्रत्याहारे अस्ति। अतः इत्युक्ते जकारस्य इदानीं चर्त्वं विधास्यते। केन सूत्रेण? खरिच। यतोहि अयं जकारः अपि झल् प्रत्याहारे आगच्छति खलु? अतः अस्य चर्त्वं विधास्यते। तर्हि तच् इति चकारादेशः इदानीं श्लोकेन अस्ति। अस्तु, तच् अस्ति, पुनः श्लोकेन अस्ति। इदानीं षष्ठोटि इति सूत्रेण अत्र शकारस्य छकारादेशः न प्राप्तः, किन्तु अस्माभिः अत्रापि शकारस्य छकारादेशः इष्यते, यतोहि तथा प्रयोगः दृश्यते। अतः छत्वम् अमीति वाच्यम् इति वार्तिककारेण अतिरिक्तं वचनं कृतम्। अयम् इदानीं लकारः अम् प्रत्याहारे आगच्छति खलु? लकारः कुत्र अस्ति? अयं लकारः लण् इत्यत्र। हयवरट् इत्यनन्तरं लण् पुनः नमोमणनम् मकारपर्यन्तम् अम् प्रत्याहारः स्वीकरणीयः। अतः अयमपि लकारः अम् प्रत्याहारे अस्ति। अतः इदानीं शकारस्य कः आदेशः भविष्यति? छकारादेशः। किन्तु सः अपि छकारादेशः विकल्पेन भविष्यति, यतोहि सूत्रस्य यः विषयः तस्मिन्नेव विषये वार्तिकस्यापि प्रवृत्तिः। अतः अत्रापि अन्यतरस्याम् इत्यस्य ग्रहणं भविष्यति। तर्हि यस्मिन् पक्षे छकारादेशः तस्मिन् पक्षे किं रूपं भविष्यति वदन्तु? तच् अस्ति, तच् पुनः श्लोकेन जातम् इदानीं। श्लोकेन, तच् श्लोकेन मेलयामश्चेत् तच् श्लोकेन। सम्यक् खलु? अथवा तच् श्लोकेन इत्यपि भविष्यति खलु? यस्मिन् पक्षे छकारादेशः नास्ति तदानीं किं रूपं भविष्यति? तच् पुनः श्लोकेन। एतत् मार्जयामः। सम्यक् खलु? तच् श्लोकेन, तच् श्लोकेन पुनः तच् श्लोकेन, एतद् रूपद्वयमपि भवति। अत्र शकारस्य छकारादेशः कथं भवति? सूत्रेण वार्तिकेन वा? अत्र केन वार्तिकेन भवति? छत्वम् अमीति वाच्यम् इति वार्तिकेन अत्र इदानीं शकारस्य विकल्पेन छकारादेशः क्रियते। एतदेव उदाहरणम् अत्र दत्तं। छत्वम् अमीति वाच्यं पुनः तत् श्लोकेन। सम्यक् खलु? एतत् स्पष्टं? स्पष्टम् अस्ति? कश्चन प्रश्नः अस्ति चेत् पृच्छन्तु। वदन्तु। किमिति? आम्, सत्यम्। एतत् किमर्थं नोक्तम् इति तु न वक्तुं शक्नुमः, किन्तु पश्यन्तु, तेभ्यः किं सूत्रं कृतं? षष्ठो अटि इति कृतं खलु? किन्तु अस्माभिः अम् प्रत्याहारे परे अपि क्वचित् क्वचित् छकारादेशः दृश्यते। मया उक्तमासीत् खलु, वार्तिकस्य लक्षणम् उक्तमासीत्। उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तद् ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञाः विचक्षणैः इति वार्तिकस्य लक्षणं भवति। अतः सूत्रे यद् उक्तं, किन्तु तेन यदि लक्ष्ये काचित् न्यूनता दृश्यते तदानीम् एव तु वार्तिकस्य आरम्भः क्रियते।
वार्तिकम् अतिरिक्तं वचनं भवति खलु। अत्र अमि इति वक्तव्यम् आसीत्, वार्तिकानुसारम् अत्र अमि इति वक्तव्यम् आसीत्, पाणिनिना अमि इत्येव वक्तव्यम् आसीत्, अतः एव छत्वम् अमीति वाच्यम् इति वार्तिककारेण निर्देशः कृतः। अस्तु, किन्तु सूत्रकारेण इदानीं नोक्तं चेत् अस्माभिः किं कर्तुं शक्यते, अतिरिक्तं वार्तिकवचनेन कार्यं चालनीयम्। अस्तु, किन्तु ये सूत्रस्य अङ्गीकर्तारः, ये वार्तिकस्य प्रत्याख्यानं कुर्वन्ति, ते एवमपि वदन्ति यत् पाणिनेः आशयः अत्रापि अस्ति, एवं कृत्वा व्याख्यादिकं कृत्वा ते सूत्रस्यैव सार्थक्यं प्रतिपादयन्ति, पुनः सूत्रेणैव सर्वमपि कार्यं चालयन्ति। किन्तु स्पष्टप्रतिपत्तये वार्तिकस्य आवश्यकता अस्ति, यतोहि अस्मादृशानां कृते ये लक्षणैकचक्षुष्काः सन्ति, लक्ष्यं न जानन्ति सम्यक्तया, लक्षणं दृष्ट्वा दृष्ट्वा कार्यं कुर्वन्ति, तेषां कृते वार्तिकम् आवश्यकम् अस्ति। तदानीमेव अस्माभिः ज्ञास्यते यत् अम् प्रत्याहारे परे अपि शकारस्य छकारादेशः भवति, यतोहि सूत्रे तु अट् इति उक्तं, तत्र अमिति तु नोक्तम्, अतः छत्वम् अमीति वाच्यम् इति अतिरिक्तं वचनं कृतं वार्तिककारेण। सम्यक् खलु? अस्तु, आं वदन्तु। किमिति? नहीं, प्रथमं नहीं, किमपि आवश्यकम्, अत्र केवलं झय प्रत्याहारस्थवर्णः आगच्छति, इत्युक्ते झयः परस्य। आम् आम् एवं वक्तुं शक्यते वा? प्रथमव्यञ्जनम् अस्ति, झय इति अपेक्षितं खलु। झय किमिति? आम्, तद् वक्तुं शक्यते। पश्यन्तु, सूत्रस्य यदि परिस्थितिं पश्यामः, पश्यन्तु अत्र अस्माभिः यद्यद् उदाहरणं दृष्टं तत्र सर्वत्र एवं किमर्थं लिखितम्, एवं झय प्रत्याहारे तु चतुर्थ तृतीय द्वितीय प्रथमाक्षराणि आगच्छन्ति, किन्तु इदानीं यदा यदा अस्य विषयः भवति षष्ठोटि इत्यस्य, तदानीं प्रायः स्तोश्चुनाश्चु खरिश्च इत्यनयोः प्रवृत्तिः भवत्येव। इदानीम् अस्माभिः यद् उदाहरणं दृष्टं तत्र एतद् दृष्टं खलु, अतः पूर्वं चर्त्वं विधाय एव अस्य प्रवृत्तिः भवति, यतोहि खरिच इत्यनेन अस्य बाधः क्रियते परत्रिपादित्वात्। अतः एव तत्र एवं लिखितं यत्र प्रथमाक्षरानन्तरं, वर्गीय प्रथमाक्षरानन्तरं, यतोहि चर्त्वानन्तरं चर्त्वं विधीयते चेत् प्रथमाक्षरम् एव भवति, आम्, अतः एवं लिखितं। किन्तु सूत्रस्य यदि साक्षात् परिस्थितिं पश्यामः तर्हि भवितुं शक्नोति, यदि अत्र झय शकारानन्तरम् अट् उक्तं चेत् सर्वमपि लक्ष्यं तु वयं न जानीमः खलु। इत्युक्ते संसारे यावन्तः अपि शब्दाः सन्ति तेषां संज्ञानं तु नास्ति। तस्य कृते महाभाष्ये वचनमपि अस्ति यत् वेदस्य एताः शाखाः सन्ति, पुनः सप्तद्वीपाः सन्ति, तत्र के शब्दाः प्रचलिताः इति अस्माभिः न ज्ञायन्ते। अतः सूत्रकारेण यद् वचनं कृतं तत् विचिन्त्यैव कृतं स्यात्। ते लक्ष्यैकचक्षुष्काः आसन्, तेषां कृते सर्वेषां लक्ष्यज्ञानम् आसीत्, अतः ते एवं वचनं कृतवन्तः चेत् एतादृशमपि उदाहरणम् अवश्यं भवेत्, यत् अस्माकं दृक्पथम् इदानीं नागतमस्ति। किन्तु अस्माभिः दृष्टिपथे यद् आगतं तत्र सर्वत्र प्रायः चर्त्वविधानानन्तरम् एव षष्ठोटि इत्यस्य प्रवृत्तिः दृश्यते। आम्, इदानीं यावत् यद् लक्षणम् अस्य उदाहरणरूपेण मनुष्यैः सङ्कलितम् अस्ति, वैयाकरणैः सङ्कलनं कृतं, तत्र प्रायः एवं दृश्यते, अतः तत्र एवं लिखितं स्यात्। किन्तु अहं द्रक्ष्यामि यदि साक्षात् एतादृशम् उदाहरणं मिलति यत्र चर्त्वं न विधास्यते तदहं द्रक्ष्यामि, किन्तु प्रायः दृक्पथं नागतं स्यात्, अतः एव तथा निष्कर्षरूपेण, यतोहि ये सन्धिपुस्तकं लिखितवन्तः खलु ते बहु अनुसन्धानपूर्वकम् एव लिखितवन्तः सन्ति, अतः प्रायः ये आम्, संस्कृतभारत्याः एव अस्ति एतत् पुस्तकम् अस्ति, मया दर्शितम् आसीत् एतत् पूर्वमपि। अस्तु,
एकस्य संस्कृतभारती बेङ्गलूरुतः एतत् जातमस्ति। आम्, तर्हि अत्र एतदर्थं निष्कर्ष एतत् किम् अस्ति, सरलीकृतम् अस्ति अस्माकं कृते, अतः झयनन्तरम् एतत् प्रक्रिया सर्वथा दर्शयन्ति इति न कृत्वा तथा उक्तमस्ति। सम्यक् खलु? अस्तु, इदानीम् अग्रे चलामः। अन्य कश्चन प्रश्नः अस्ति? अस्तु, आं वदन्तु। पश्यतु, तत् शिवः तद् शिवः इति अस्ति। आम्, अस्ति खलु? वदन्तु। तत्र आदौ अस्माभिः दृश्यते एतद् स्तोष्टुनाष्टुः भवति वा न इति, अनन्तरं स्तोष्टुनाष्टुः इति, आम्, तद् द्रष्टव्यं, तदनन्तरं खरीच तद् सूत्रं द्रष्टव्यं, तदनन्तरं षष्ठोटि तद् सूत्रं भवति वा न इति द्रष्टव्यं। तथा मार्गः वा अथवा भिन्नकार्यः वा? इत्युक्ते पूर्वं किम् अस्ति पश्यन्तु, अस्माभिः पूर्वम् अस्य प्रवृत्तिः अस्ति इति न ज्ञायते। पूर्वं किम् अस्ति, वयं षष्ठोटि इति सूत्रं स्वीकृत्य उदाहरणं स्वीकुर्मः। अस्तु, पुनः तद् शिवः इत्यत्र यदा षष्ठोटि इत्यस्य प्रवृत्तिं कर्तुं वयम् इच्छामः तदानीं खरिच इति सूत्रम् उपतिष्ठते, यतोहि अस्माकं संज्ञानम् आगच्छति, अरे अरे अत्र तु खर अपि अस्ति खलु, अतः खरिच इति परे चर्तुमपि भवेत् अत्र। अस्तु, एवं संज्ञानं भवति, यतोहि साक्षात् तद् अस्ति पुनः तद् अस्ति, एतद् अस्माभिः अनन्तरं प्रक्रियारीत्या मनसि धार्यते, किन्तु संज्ञानं कथं भवति, प्रैक्टिकली वयं पश्यामः चेत् षष्ठोटि इत्यस्य सूत्रस्य यथा बहुधा प्रश्नः कृतः खलु, अत्र जलां जशो अन्ते इत्यस्य प्रवृत्तिः नास्ति वा, तर्हि अस्माभिः जलां जशो अन्ते इति सूत्रं स्वीकृत्य उदाहरणं न स्वीक्रियते, भिन्ने सूत्रे उदाहरणं स्वीकृतम्, अतः तस्य सूत्रस्य एव विषयः इति अस्माकम् अङ्गीकारः भवति सामान्येन, किन्तु पुनः अस्माकं दृष्टिः गच्छति, अरे खर प्रत्याहारः अस्ति, अत्र तु चर्तुमपि भवितुम् अर्हति, किन्तु तदानीं पूर्वत्र सिद्धम् इति सूत्रम् उपतिष्ठते। यत् खरिच इत्यस्य विषयः दृश्यते चेत् भवान् षष्ठोटि इति कर्तुं न शक्नोति, खरिच इत्येव करणीयम्। पुनः अपि दृष्टिः गच्छति यत् अत्र तु शकारः अस्ति, तवर्गः अस्ति, स्तोष्टुनाष्टु इत्यस्यापि विषयः भवितुम् अर्हति, अतः पुनः स्तोष्टुनाष्टु इति सूत्रदृष्ट्या खरिच इति सूत्रम् असिद्धं भवति, पूर्वत्र सिद्धम् इति सूत्ररीत्या, अतः स्तोष्टुनाष्टु इति सूत्रं खरिच इति सूत्रं बाधते, खरिच इति सूत्रं षष्ठोटि इति सूत्रं बाधते, अतः सर्वप्रथमं स्तोष्टुनाष्टु इत्यस्य प्रवृत्तिः। एवं काचित् प्रक्रिया भवति मम मत्या। अस्तु, सम्यक् खलु? सम्यक् अस्ति? अस्तु, अग्रे चलामः। अस्माकम् अग्रिमं सूत्रम् अस्ति, इदानीम् एतत् तु छकारविधायकं सूत्रमासीत् खलु, इदानीं वयं अनुस्वारविधायकं सूत्रं द्रक्ष्यामः। एतच्च बहु लेखनदृष्ट्या अत्यन्तं महत्त्वपूर्णं सूत्रं भवति। मोनुस्वारः अत्यन्तं सरलं सूत्रम् अस्ति, किन्तु अस्य लेखने बहु इत्युक्ते अवधानपूर्वकं लिखामः चेत् शुद्धं लिखामः, पुनः सावधानतया न लिखामः चेत् अशुद्धता जायते। मोनुस्वारः इति सूत्रस्य कः अर्थः इदानीं विचारयामः। अत्र मः इति प्रथमं पदम्, अस्तु, पुनः अनुस्वारः इति द्वितीयं पदम्, सम्यक् खलु? अनुस्वारः अनुस्वारः इति एवं भवति किञ्चन खलु, अत्र कश्चन वर्णः भवति, पुनः एवं बिन्दुसदृशं रूपम् अनुस्वारः इत्युच्यते, सम्यक् खलु? एतद् वयं जानीमः लौकिकप्रयोगेन। अतः अनुस्वारः, पुनः मः अस्ति, मः इति षष्ठी एकवचनस्य रूपं, यद्यपि प्रथमा बहुवचनेपि भवति, पंचमी एकवचनेपि भवति, किन्तु अस्माकम् अत्र यः अभिप्रायः तदनुगुणं मः इति षष्ठीकवचनम् एव अस्ति, सम्यक् खलु? पुनः अनुस्वारः अस्ति, अनुस्वारः इति प्रथमान्तं पदम्, अतः कस्य बोधकः? आदेशस्य बोधकः। पुनः मः इति षष्ठ्यन्तं पदमस्ति, अत्र
अत्र पदद्वयम् इतोपि अत्र सम्बध्यते। एकं सूत्रम् अस्ति अत्र हलि सर्वेषाम् इति। एतत् सूत्रं यद्यपि अस्माकं पाठे न गतम् इदानीं यावत्, तथापि अत्र अनुवृत्तिः अपेक्ष्यते, अतः लिख्यते हलि सर्वेषाम्। हलि सर्वेषाम् इति सूत्रमस्ति। अष्टाध्यायीक्रमे द्रष्टुं शक्नुवन्ति, इतः पूर्वमेव भवेत् एतत्। हलि सर्वेषाम् अस्ति, ततः हलि इति पदम् अनुवर्तते। किं पदम् अनुवर्तते? हलि इति पदम् अनुवर्तते। अतः हलि। पुनः हलि इत्यत्र का विभक्तिः अस्ति वदन्तु? सप्तमी विभक्तिः अस्ति। अतः अत्र का परिभाषा आगमिष्यति? तर्हि हलि परे इत्यर्थः भविष्यति खलु अस्य फलितम्, अतः परे इति लेखितुं शक्यते। सम्यक्। पुनः पदस्य इत्यस्य अधिकारः अस्ति। पदस्य इति अधिकारसूत्रमस्ति, पूर्वमपि अस्माभिः चर्चितम् अस्ति अस्य विषये। अतः अत्र पदस्य इत्यस्यापि अधिकारः आयास्यति। पदस्य इत्यस्य अधिकारः अस्ति। अत्र अस्य अधिकारक्षेत्रं पश्यामः चेत् मोनुस्वारः तत्र अन्तर्भवति अस्ति। सम्यक् खलु? तर्हि पदस्य इति षष्ठ्यन्तं पदमस्ति इदानीं। पुनः म इति षष्ठ्यन्तं पदमस्ति। अतः म इति पदस्य इत्यस्य विशेषणं भवति। सम्यक् खलु? तर्हि मः इति अस्य विशेषणं भवति। पुनः वयं जानीमः विशेषणं तदन्तस्य बोधकं भवति खलु? किं सूत्रं वदति एतत्? येन विधिः तदन्तस्य। तर्हि मः इति मान्तस्य। मान्तस्य इति अर्थः भवति अस्य। अतः मान्तस्य पदस्य अनुस्वारः भवति हलि परे इति इदानीं सूत्रार्थं फलति। अस्तु, प्रथमः अंशः अस्य अयं। पुनः मान्तस्य पदस्य पुनः हलि परे अनुस्वारः आदेशः इति वक्तुं शक्यते अस्माभिः। सम्यक् खलु? पुनः मान्तस्य पदस्य अनुस्वारः क्रियते, तर्हि पूर्णस्य पदस्य स्थाने आदेशः अत्रापि प्राप्तः। किन्तु अत्र का परिभाषा पुनः उपतिष्ठते? षष्ठ्यन्तेन। यतोहि षष्ठी निर्दिष्टस्य स्थाने मान्तस्य पदस्य स्थाने आदेशः करणीयः। अतः षष्ठी निर्दिष्टस्य स्थाने यः आदेशः स कस्य भवति? अन्त्यस्य अलः भवति। अत्र अलोन्त्यस्य इति आगच्छति। तत् किं वदति? कस्य स्थाने इदानीम् आदेशः भविष्यति वदन्तु? मान्तस्य पदस्य इति उक्ते सति कस्य स्थाने आदेशः? पश्यन्तु, रामम् अस्ति यथा। आम्, मकारस्य स्थाने। यतोहि षष्ठी निर्दिष्टस्य अयं मान्तस्य पदस्य इति षष्ठ्यन्तेन निर्दिष्टः अस्ति रामम् इति। अस्तु, उदाहरणाय केवलं पश्यामः वयम्। अत्र मान्तस्य पदस्य मान्तं पदमस्ति रामम् इति। अतः षष्ठ्यन्तेन निर्दिष्टम् अस्ति रामम् इति पदम्। अतः तस्य अन्त्यस्य अलः आदेशः भविष्यति। अतः मान्तस्य पदस्य अन्तिमं किं भविष्यति? मकारः एव। अतः अस्य मकारस्य स्थाने अनुस्वारः भवति। कदा भवति? यदा हल प्रत्याहारस्थः वर्णः परे भवति तर्हि। सम्यक् खलु? तर्हि अस्य परिस्थितिं पश्यामः। वयं सर्वे जानीमः यद्यपि एनम् उपयुञ्ज्महे अपि। आम्, पदान्तस्य मकारस्य इत्युक्ते पदस्य इति अत्र अधिकारसूत्रम् अस्ति खलु? सूत्रं सम्पूर्णम् अनुवर्तते। एवं किम् उच्यते? विशेषणं तदन्तस्य बोधकं भवति। वयम् अधिकारं तद्वदेव स्थापयितुम् इच्छामः। अत्र सूत्रं यथा लिखितं मान्तस्य पदस्य इति वदामः चेत् मकारान्तपदं गृह्यते। सम्यक् खलु? मान्तस्य पदस्य। किन्तु पदान्तस्य मस्य इति लिखामः चेत् समस्या एव न भवति। पदान्ते मकारः भवेत्, तर्हि अलोन्त्यस्य इत्यस्य आवश्यकता न भवति अस्माकं कृते। सम्यक् खलु?
सम्यक् अस्ति। पदान्तस्य मस्य इति वदामः चेत् अलुङ्क्यस्य इत्यस्य आवश्यकता न भवति, भवितुम् अर्हति क्वचित्। एवम् इदानीं व्याख्यासु मकारस्यैव विशेषणत्वं स्वीकृतमस्ति। एवं किमर्थं न स्वीकृतम् इति अहम् अन्विष्य किञ्चित् वदिष्यामि। अस्तु, अथवा एवम् अपि क्वचित् व्याख्या कृता वा इति अहं दृष्ट्वा वदिष्यामि। सम्यक् खलु? तर्हि इदानीं मान्तस्य पदस्य इति कृत्वा यदि क्रियते चेत् अत्र किम् अहं वदिष्यामि, श्वः वदिष्यामि। अस्तु, तर्हि इदानीम् अत्र मकारान्तं पदम् अपेक्षितं, पदं भवेत् किन्तु मान्तः भवेत्, पुनः हल् परे भवेत्। इत्युक्ते अत्र मकारः भवेत् इत्यपि वक्तुं शक्नुमः, पदं भवेत्, पदस्य भवेत्। अस्तु, एवमत्र उक्तमस्ति खलु, मकारः भवेत् पुनः पदस्य भवेत्, अन्तिमः भवेत् इति तु अन्वन्त्यस्य इत्यनेन अस्माभिः ज्ञातम्। पदस्य मकारस्य स्थाने वदिष्यामि, चिन्ता नास्ति। पुनः हल् अस्ति, अतः हलि परे, हल् प्रत्याहारे प्रायेण आगच्छन्ति खलु, अतः हल् प्रत्याहारे परे अनुस्वारविधानम् अनेन क्रियते। अस्य उदाहरणं वयं पश्यामः। अत्र दत्तमस्ति हरिं वन्दे इति। हरिम् अस्ति, हरिम् इति पदमस्ति, अतः वन्दे इति अस्ति। पुनः अत्र व इति हल् प्रत्याहारे आगच्छति खलु, अतः मकारस्य अत्र अनुस्वारः आदेशः भविष्यति। अतः हरिं पुनः वन्दे इति। केन सूत्रेण अत्र अनुस्वारादेशः? अनुस्वारः इत्यनेन। सम्यक् खलु? हरिं वन्दे इति। अत्र अस्माभिः केवलम् एतदेव द्रष्टव्यं, यदि मान्तं पदमस्ति इत्युक्ते अत्र मकारः अस्ति, पुनः अस्माभिः हलवर्णः लेखनीयः चेत् सर्वदैव तस्य अनुस्वाररूपेण लेखनं करणीयं। यदि अत्र मकारः लिख्यते चेत् अशुद्धम् उच्यते। सम्यक् खलु? हरिं वन्दे इति मकारम् अत्र लिखामः चेत् अशुद्धम् उच्यते। अत्र हरिम् इति अनुस्वारः करणीयः एव। सम्यक् खलु? यतोहि विधानमस्ति, अत्र शास्त्रविधानमस्ति मोनुस्वारः इति। यदि अत्र अच् वर्णः अस्ति, यदि पश्यन्तु अत्र हल् न भविष्यति। यथा अच् अस्ति, गृहम् आगच्छामि, एवं कृत्वा यदि किमपि वयं वक्तुम् इच्छामः, गृहम् अस्ति, पुनः अस्ति, यदि अत्र अच् वर्णः अस्ति तर्हि अत्र मकारस्य स्थाने अनुस्वार आदेशः न भविष्यति। सम्यक् खलु? अत्रापि त्रुटिः क्रियते अस्माभिः। गृहम् अस्ति इति प्रायः लिखामः, किन्तु एतत् शुद्धं न भवति। किमिति? गृहम् अस्ति, गृहम् अस्ति इत्येवम् अच् अस्ति चेत् मकारस्यैव प्रयोगः, पुनः अनुस्वारः इत्युक्ते हलवर्णः अस्ति अग्रे चेत्, पदान्तमकारः अस्ति चेत् तस्य अनुस्वारादेशः क्रियते। अस्तु, इत्युक्ते मान्तं पदमस्ति, तस्य अन्त्यस्य स्थाने पुनः अनुस्वारादेशः क्रियते। सम्यक् खलु? इदानीं अस्य अस्माकं पार्श्वे बहूनि उदाहरणानि अस्य अस्माकं दृक्पथे आगच्छति लेखनक्रमे, अध्ययनक्रमे। तत् सङ्कलय्य अहं कांश्चन उदाहरणानि कानिचन प्रेषयिष्यामि। तत् लिखित्वा बहु सरलमस्ति, तस्य लेखनं कृत्वा प्रेषणीयम्। अस्तु, तर्हि मोनुस्वारः इत्यत्र प्रायः एतावान् एव विषयः अस्ति। अनेन अनुस्वारादेशः क्रियते। पुनः कस्य स्थाने अनुस्वारादेशः क्रियते? मकारस्य स्थाने अनुस्वारादेशः क्रियते। कदा क्रियते? हलि परे क्रियते। पुनः स च मकारः कीदृशः भवेत्? पदस्य अन्त्ये विद्यमानः भवेत्, पदस्य अंशः भवेत्, पुनः अन्तिमांशः भवेत्। अस्तु, तर्हि मोनुस्वारः इत्यनेन अनुस्वारादेशः क्रियते। अस्तु, पुनः इतः परम् अपि अनुस्वारविधायकम् एव शास्त्रम् आगच्छति। नश्च पदान्तस्य झलि, नश्च पदान्तस्य झलि। किं सूत्रमस्ति?
झलि। अत्र नः च इति उक्तं, नश्च, नः च, पुनः अपदान्तस्य पुनः झलि इति पदमस्ति, झलि इति पदमस्ति। अत्र पश्यामः, मूलस्वरः इत्येतत् सूत्रानन्तरं साक्षात् एव नश्चापदान्तस्य झलि इति सूत्रं पठितमस्ति। तत्र मूलस्वरः इत्यत्र कस्य स्थाने आदेशः विहितः? मकारस्य स्थाने। अतः नश्च इत्युक्ते चकारेण अत्र मकारस्यापि ग्रहणम्। अस्तु, मः इत्यस्यापि ग्रहणं। मः इति षष्ठ्यन्तम् आसीत् तत्र, अतः मः इत्यपि आगच्छति। पुनः नः इति पदे अस्ति, एतदपि षष्ठ्यन्तं पदमस्ति। पुनः अत्रापि मः अपि आगच्छति मूलस्वरः इति सूत्रात्, पुनः अनुस्वारः इत्यपि आगच्छति। सम्पूर्णम् एव सूत्रं प्रायः सम्बध्यते अत्र। अस्तु, मः इत्यपि आगच्छति। चकारफलेन मकारस्यापि ग्रहणं भवति, यतोहि नकारस्य स्थाने आदेशः उक्तः नः च। अतः च इत्युक्ते नकारस्य स्थाने अपि एतेन आयाति यत् मकारस्य स्थानेपि अयम् आदेशः भवति, यद् अत्र विद्यमानम् अस्ति। पुनः अनुस्वारः इत्यपि पदं मोनुस्वारः इति सूत्रात् अत्र सम्बध्यते। तर्हि अनुस्वारः अत्र आदेशः अस्ति स्थाने वा? आदेशः अस्ति। तर्हि अनेन सूत्रेणापि अनुस्वारः आदेशः क्रियते। सम्यक् खलु? कदा क्रियते पुनः? कस्य स्थाने क्रियते इति पश्यन्तु। नकारस्य मकारस्य च स्थाने। इदानीं पदस्य अधिकारः आसीत्, एतदर्थम् अपदान्तस्य इति वक्तव्यम् अभवत्। अतः यतोहि अस्माभिः नकारस्य मकारस्य स्थाने झलि परतः यः अनुस्वारादेशः इष्टः, स पदान्तस्य नकारमकारयोः आदेशः नेष्यते। किन्तु अपदान्तस्य नकारस्य मकारस्य च स्थाने अनेन अनुस्वारादेशस्य विधानं क्रियते। केन सूत्रेण? नश्चापदान्तस्य झलि इति सूत्रेण। अस्तु, तर्हि अपदान्तस्य नस्य मस्य च स्थाने एवम् अस्य अन्वयः भवति। अपदान्तस्य इति अत्र सम्बध्यते। पुनः नकारस्य नः इति षष्ठ्यन्तम् अस्ति, अतः नकारस्य इति लेखितुं शक्यते खलु? पुनः मः इति षष्ठ्यन्तं मकारस्य षष्ठ्यन्तम् अस्ति, अतः स्थाने इति पदं सम्बध्यते। अतः अपदान्तस्य नकारस्य मकारस्य च स्थाने, सम्यक् खलु? चकारः समुच्चयार्थः। अपदान्तस्य नकारस्य मकारस्य च स्थाने झलि परे, झलि इति सप्तम्यन्तम् अस्ति, अतः तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषया कः अर्थः? झलि परे इत्यर्थः। अस्तु, तर्हि अपदान्तस्य नकारस्य मकारस्य च स्थाने झलि परे अनुस्वारः आदेशः भवति इति अनेन सूत्रेण उच्यते। सम्यक् खलु? नश्चापदान्तस्य झलि इति सूत्रेण। अत्र परिस्थितिं पश्यामः। अत्र नकारः अपेक्षितः अथवा मकारः अपेक्षितः, किन्तु अयं नकारमकारौ कीदृशौ भवेत्? तर्हि अपदान्तः भवेत्, अपदान्तः भवेत्। पुनः अत्र झल प्रत्याहारस्थवर्णः अपेक्षितः। सम्यक् खलु? तर्हि अपदान्तस्य नकारमकारयोः स्थाने अनुस्वारादेशः भवति। सम्यक् खलु? एवं लिखितुं शक्यते। अस्य उदाहरणं पश्यामः, तर्हि स्पष्टता भविष्यति। अत्र किम् अस्ति? अस्य उदाहरणेषु अवान्तरसूत्राणां प्रवृत्तिः भवति, किन्तु साक्षात् वयं दर्शयामश्चेत्
यशांसि इति उदाहरणं दत्तमस्ति। एतस्य यशांसि इति उदाहरणं दत्तमस्ति अस्य नश्चापदान्तस्य झलि। अस्तु, एतस्य अर्थं पश्यामः पूर्वम्। अत्र लिखितं ग्रन्थे नश्चापदान्तस्य झलि इति सूत्रं, पुनः लिखितं नस्य मस्य च अपदान्तस्य झल्यनुस्वारः। झलि अनुस्वारः इत्यत्र सन्धिकार्यं कृतमस्ति। अत्र सम्यक् खलु? तर्हि झलि अनुस्वारः, अत्र इकारस्य स्थाने यकारादेशः केन सूत्रेण? इको यणचि इति सूत्रेण। अतः नस्य मस्य च अपदान्तस्य इत्यत्रापि दीर्घसन्धिः अस्ति। अतः चापदान्तस्य झल्यनुस्वारः इत्युक्ते झलि परे अनुस्वारादेशः। अत्र उदाहरणं पश्यामश्चेत् यशांसि अस्ति। पश्यन्तु, यशान् अस्ति, एतस्य प्रक्रियां द्रक्ष्यामः। यशान् अस्ति, पुनः सि अस्ति, सम्यक् खलु? अत्र यशांसि इति एकमेव पदमस्ति, अतः अत्र पदान्तनकारः नास्ति, इत्युक्ते अपदान्तः अस्ति। पदस्य अन्तिमः नकारः नास्ति, अपि तु अपदान्तः नकारः अस्ति। कथमिति द्रक्ष्यामः। पुनः सकारः झल् प्रत्याहारे आगच्छति खलु? यतो सि इति दृश्यते चेत् सकारः अस्ति, पुनः इकारः अस्ति। अतः अपदान्तस्य नकारस्य स्थाने अनेन नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः विधीयते, अनुस्वारादेशः क्रियते। तर्हि यशांसि इति रूपं भवति। सम्यक् खलु? अत्र यशांसि एवं लिखामः चेत् अशुद्धम्। यशांसि अस्ति खलु? यशः यशसि यशांसि। अस्तु, अत्र नकारं लिखामः चेत् अशुद्धम् अस्ति। अत्र अनुस्वारः एव लेखनीयः, यतोहि नश्चापदान्तस्य झलि इति सूत्रमस्ति अस्माकं पार्श्वे। इदानीम् अस्य प्रक्रियां पश्यामः किञ्चित्। एतत् स्मर्यते खलु? इदानीं मार्जयामि। यशस् शब्दः अस्ति। यशस् शब्दः अस्ति। यशस् शब्दः भवति। पुनः अत्र जस् विभक्तिः आगच्छति। बहुवचनस्य विभक्षायाम् अत्र जस् विभक्तिः आगच्छति। जसः षि इति एकं सूत्रमस्ति, तेन जसः स्थाने षि आदेशः क्रियते। अस्तु, तर्हि अस्य स्थाने षि आदेशः यशस् अस्ति अत्र। पुनः षि सर्वनामस्थानम् इति एकं सूत्रमस्ति, तेन षि इत्यस्य सर्वनामस्थानसंज्ञा भवति। एवं सर्वनामस्थानसंज्ञा सामान्येन केन सूत्रेण क्रियते? स्मर्यते खलु? आम्, सुडनपुंसकस्य इत्यनेन सर्वनामस्थानसंज्ञा क्रियते। किन्तु षि इति यः आदेशः जातः तस्यापि सर्वनामस्थानसंज्ञा, जस् इत्यस्य सर्वनामस्थानसंज्ञा भवति नपुंसकभिन्ने, किन्तु यशः यशसि यशांसि नपुंसकमस्ति। अतः अत्र षि इत्यस्यापि नपुंसकभिन्ने एवं सर्वनामस्थानसंज्ञा क्रियते, किन्तु नपुंसकेऽपि सर्वनामस्थानसंज्ञा भवतु, एतदर्थं षि सर्वनामस्थानम् इति अतिरिक्तं विधानं कृतम्। अतः अस्यापि सर्वनामस्थानसंज्ञा अस्ति। सर्वनामस्थानसंज्ञा अस्ति। अस्तु, सर्वनामस्थानम् अस्ति चेत् नपुंसकस्य झलचः इति एकं सूत्रम् अस्ति। नपुंसकस्य झलच अनेन नुमागमः क्रियते। नुम् इति पुनः मित् आगमः भवति। अत्र नुमागमः भवति इति अवगच्छन्तु। नुम् अस्ति, अत्र उ इत्यस्य इतसंज्ञा, पुनः म इत्यस्य इतसंज्ञा न इति अवशिष्यते। नु इति मित् आगमः अस्ति, अतः मिदचून्त्यात् परः अन्त्य अच् अनन्तरं भवति। इत्युक्ते अन्त्य अच् कः अस्ति? अत्र शकारोत्तरम् अकारः अस्ति खलु? अतः ततः परे भविष्यति नुमागमः। अतः यश पुनः न भविष्यति, पुनः स अस्ति। अस्तु, नुमागमः जातः। पुनश्च एकं दीर्घविधायकं सूत्रमस्ति, शान्तमहतः संयोगान्तस्य।
दीर्घः क्रियते, संयोगान्तस्य उपधायाः दीर्घः क्रियते। इत्युक्ते संयोगस्य उपधाया भवति। इदानीम् अत्र पश्यामः चेत् अलोन्त्यात् पूर्व उपधा इत्यनेन सामान्येन नकारस्य उपधा संज्ञा अस्ति, किन्तु शान्तमहतः संयोगोपधस्य शान्तमहतः संयोगस्य इति सूत्रमस्ति, तेन संयोगस्य उपधा अपेक्षिता। इदानीं वयं जानीमः संयोगसंज्ञा हलोनन्तरः संयोगः इत्यनेन अज्भिर्व्यवहितहलां भवति खलु, अतः न स इत्यनयोः संयोगसंज्ञा। इदानीं संयोगस्य उपधा का इति चेत् अत्र यः अकारः अस्ति तस्य उपधा संज्ञा भविष्यति अत्र, सम्यक् खलु। अतः अस्य उपधायाः दीर्घः क्रियते चेत् यशान् अत्र शकारस्य इति संज्ञा भवति, इकारः अवशिष्यते। शकारस्य इति संज्ञा केन? लशक्व तद्धितो इत्यनेन, सम्यक् खलु। अतः इ इति अवशिष्यते, पुनः अत्र दीर्घः कृतः यशान्, पुनः स अपि अस्ति अत्र, पुनः इ अस्ति। इदानीं पश्यन्तु अत्र यः नकारः अस्ति स पदान्तः अस्ति अपदान्तः? अपदान्तः अस्ति, स्पष्टं खलु। एवं प्रकारेण नकारः मध्ये एव आगच्छति। पदं तु अस्माकम् एतत् पूर्णम् अस्ति, जश् प्रत्ययान्तं पदमस्ति खलु। अतः पुनः यशान् इति पदान्तः नकारः अत्र नास्ति, पदस्य मध्ये एव विद्यते। अतः अस्य कृते अतिरिक्ततया अत्र अनुस्वारविधानाय सूत्रं भगवता पाणिनिना कृतं। किं सूत्रमस्ति? नश्चापदान्तस्य झलि, नश्चापदान्तस्य इत्येवमेव वक्तव्यं, यतोहि अपदान्तस्य इति वक्तव्यं खलु अस्माभिः। अतः अपदान्तनकारः अस्ति चेत् अस्य स्थाने अनुस्वारः अत्र क्रियते, सम्यक् खलु। अतः यशांसि इति रूपम्। आं वदन्तु। अपदान्तः सुप्तिङन्तं पदं यः सुप्तिङन्तं मध्ये नागच्छति सः अपदान्तः। सुप्तिङन्तं मध्ये नागच्छति, अथवा यत्र स्वादिष्वसर्वनामस्थाने इत्यस्य विषयः अस्ति तत्रापि नागच्छेत्, इत्युक्ते अपदान्तः भवेत्। पदसंज्ञा तत्र कथञ्चित् अपि न प्राप्तं स्यात्। इत्युक्ते नान्तं यदि अस्ति तर्हि तत्र पदसंज्ञा न भवेत्, पदान्तः नकारः न भवेत्, कुतश्चित् अपि तत्र पदसंज्ञा न प्राप्नुयात् इति आशयः अस्ति। अस्तु, सम्यक् खलु। अस्माभिः दृष्टमासीत्। आम् वदन्तु। किमिति? जशोः सि अस्ति एकं सूत्रं, जशोः सि, जसंसि इति उच्चारितं, तत् दोषयुक्तं। जशोः सि अस्ति, एतेन शि आदेशः अत्र जशोः स्थाने शि आदेशः क्रियते, सम्यक् खलु। एतस्य या प्रक्रिया अत्र अस्माभिः दृष्टा खलु, शि आदेशः पुनः दीर्घ आदेशः, एतत् सर्वं भिन्न भिन्न प्रकरणेषु अस्माकं पुरस्तात् आयास्यति। पुनः येषां सूत्राणाम् अत्र उच्चारणं तेषां स्पष्टसंज्ञानम् अस्माकं भविष्यति, सम्यक् खलु। इदानीम् अत्र पदान्तः नकारः नास्ति इति बोधयितुम् एव एषा प्रक्रिया किञ्चित् सूक्ष्मतया दर्शिता अस्ति, सम्यक् खलु। स्पष्टमस्ति? अतः यशांसि इति रूपम्, अत्र नकारलेखनं मास्तु इत्येव प्रयोजनं, सम्यक् खलु। पुनः मकारः अपि यदि अपदान्तः अस्ति तदापि ततः परे यदि झल प्रत्याहारस्थ कश्चन वर्णः अस्ति। इदानीं पश्यन्तु अत्र झल तु अस्ति एव खलु, स झल अस्ति, पुनः अपदान्तः नकारः, अतः अनुस्वारः जातः। पुनः मकारः अपि यदि एतादृशः भवति, मोनुस्वारः इत्यनेन पदान्तमकारः अपेक्षितः, किन्तु पदान्ते यदि मकारः नास्ति तदापि अनुस्वारः यदि विधातव्यः चेत् ततः परे झल प्रत्याहारस्थ वर्णः अपेक्षितः, तदानीमेव मकारस्य स्थाने अनुस्वारः। अस्य उदाहरणं यच्छन्ति, यशांसि इति स्पष्टं खलु। इदानीम् आक्रंस्यते इति उदाहरणम् अस्ति, आक्रंस्यते।
अत्र मकारस्य अनुस्वारादेशः जातः, अपदान्तस्य मकारस्य स्थाने अनुस्वारादेशः जातः अस्ति। अत्र आङ् उपसर्गः अस्ति, आङ् उपसर्गः अस्ति, पुनः क्रमो धातु अस्ति। क्रमो धातु, क्रमोपाद विक्षेपे इति कश्चन धातुः अस्ति, अतः क्रमो धातु, ततः लट् लकारं कुर्मः। पुनः अत्र उ इत्यस्य इति संज्ञा भविष्यति, केन सूत्रेण भवति वदन्तु? आम्, पुनः लकारस्य इति संज्ञा केन? अनन्त्यम् इत्यनेन, पुनः इति संज्ञानन्तरं तस्य लोपः इत्यनेन लोपो भवति। अतः आ पुनः क्रम पुनः लटः स्थाने एतत् आङ् उद्गमनि इति एकं सूत्रम् अस्ति, तेन अस्य आत्मनि अत्र यः लट् लकारः विहितः तस्य आत्मनि पदत्वम् अपेक्षितम्। अतः आत्मनेपदे परस्मैपदं भवति, पुनः आत्मनेपदं भवति। एतत् सर्वं वयं लकारार्थ प्रक्रियायां स्पष्टतया ज्ञास्यामः। तथापि अत्र आत्मनेपद प्रत्ययः आयास्यति, त आतां च एवं कृत्वा नव प्रत्ययाः परस्मैपदस्य प्रत्ययाः सन्ति, पुनः नव प्रत्ययाः आत्मनेपदे भवन्ति, अतः त इति प्रत्ययः। पुनः एकं सूत्रम् अस्ति एतो विधायकं टित् आत्मनेपदानां टेरे, एतेन टी संज्ञकस्य, इदानीं टी संज्ञकस्य भवति इति वदन्ति वा? अचुवन्त्यादिति। तर्हि अचां मध्ये यः अन्त्यः स आदिरेयस्य इत्युक्ते अत्र अकारः स्वस्यैव आदौ अस्ति व्यपदेशवद्भावेन, अतः अत्र टी संज्ञकः अकारः अस्ति, तस्य एकारः भवति, अकारस्य एकारत्वं क्रियते टित् आत्मनेपदानां टेरे एवम् अस्ति। पुनः अत्र अकारः अस्ति, अत्र अस्य एत्वं विधीयते, तर्हि ते इति लिखामि चेत् सम्यक् अस्ति, सम्यक् खलु? एवं प्रकारेण ते इति प्रत्ययः। फिर आक्रम ते अस्ति, पुनः लट् लकारः अस्ति, अतः स्यातासीन् ऋलुटोः इति एकं सूत्रम् अस्ति, तेन स्य इति प्रत्ययः, लट् लकारः नास्ति लृट् अस्ति, क्षन्तव्यः, लृट् लकारः अस्ति, अत्र लट् लकारः नास्ति, अतः स्यातासीन् ऋलुटोः इति एकं सूत्रम् अस्ति, तेन लृट् इत्युक्ते यदा टित् लकारः अस्ति, लृट् इति लृ इत्यस्य यद् ग्रहणम् अस्ति तेन लृट् इत्यस्यापि ग्रहणं भवति, अतः अस्य स्थाने यः प्रत्ययः तस्य स्य इति विकरणम् एवं प्रकारेण वक्तुं विकरणप्रत्ययः भवति स्य इति। तर्हि स्य इति ते इत्यस्य आदेशः, अतः आक्रम पुनः स्य एवम् आगच्छति अत्र, तर्हि आक्रम स्य ते एवं प्रकारेण भवति। अत्र मकारं पश्यन्तु, पदान्तम् अस्ति अपदान्तं वा? यतोहि पदसंज्ञा तु सम्पूर्णस्य ते इत्येतावत्, इयं प्रकृतिः अयं च प्रत्ययः, तर्हि प्रकृतिप्रत्ययसमुदायस्य अत्र सुप्तिङन्तं पदम् इत्यनेनैव पदसंज्ञा, यतोहि तिङन्तस्य पदसंज्ञाविधायकं सूत्रं तदेव। अतः आक्रम्स्य ते, पुनः मकारः अपदान्तः मकारः अस्ति अत्र, पुनः अत्र सकारः झल् प्रत्याहारे आगच्छति खलु, अतः झल् प्रत्याहारे अयम् आगच्छति, अतः झल् परे अस्ति, पुनः अपदान्तः मकारः अस्ति, अतः मकारस्य स्थाने कः आदेशः भविष्यति? अनुस्वारादेशः, केन सूत्रेण? आम्, नष्टापदान्तस्य झलि। तर्हि आक्रम मकारस्य स्थाने अनुस्वारं कुर्मः चेत्, एवं अनुस्वारः चेत् अनुस्वारः अत्र आयास्यति खलु, तर्हि आक्रन् पुनः स्यते अस्ति, मेलयामश्चेत् आक्रंस्यते, आक्रंस्यते, एवं प्रकारेण आक्रंस्यते इति रूपं निष्पद्यते। एतदेव उदाहरणद्वयं प्रायः अत्र दत्तमस्ति, यशांसि पुनः आक्रंस्यते इति। पुनः झलि किम् इति, झलि इत्यस्य प्रयोजनम् उक्तमस्ति, एतत् श्वः चर्चयामः। पुनः झलि किं पुनः अपदान्तस्य इति सूत्रे किमर्थम् उक्तम्, एतस्य विचारः अस्माभिः श्वः करिष्यते। अस्तु,
यतोहि एतस्य यद्यपि पदान्तस्य अपदान्तस्य प्रयोजनम् अत्र न दत्तं, किन्तु अस्माभिः द्रष्टव्यं, यतोहि सामान्य जिज्ञासा भवत्येव अपदान्तस्य किमर्थम् उक्तं, पदान्ते अस्ति चेत् न भवति वा, कुत्र न भवति इति सर्वं द्रष्टव्यं चेत् एतत् श्वः द्रक्ष्यामः। अस्तु, इदानीं कश्चन प्रश्नः अस्ति चेत् पृच्छन्तु।